मंडलोप्रियवाहितानां सर्वेभ्यो देवेभ्यो नमः बलिदानम् अहं च करिष्ये। हरिः ओम मनोज्योतिष्ठं यजनं सर्वमङ्गलादौ विश्वे देवासयमारयन्तारोऽग्निष्ठः ॐ भूर्भुवः स्वाहा। बलिदान अधिष्ठाते देवताभ्यो नमो नमः। इहागच्छयादिश पूजार्थं तम् आवाहयामि स्थापयामि पूजयामि। ॐ लक्ष्मीनारायण सांगाय सुपरिवाराय सायुधाय साशक्तिका बलिदान अधिष्ठाते देवताभ्यो नमो नमः। जलपाद्यं समर्पयामि हस्तयोरर्घ्यं समर्पयामि तदन्ते शुद्धजलस्नानं समर्पयामि। नमो नमः बलि अधिष्ठाते देवताभ्यो नमो नमः। ॐ हरिः ओम भो येन सदीपं प्रत्यक्षबलिं श्रीमन्महागणाधिपते नमः। येन सदीपं प्रत्यक्षबलिं यजमानस्य आयुकर्ता क्षेमकर्ता शान्तिकर्ता पुष्टि